सहस्राय च नमः सहस्राक्षाय च शतधन्मने च नमो गिरिजाय च शतविष्टाय च नमो वेणुष्टमाय देशमते च नमो क्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च चिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ध्याय च वस्वन्याय च नमः तस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगण्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसाण्याय च नमो वन्याय च कक्ष्याय च नमः शवाय च प्रतिश्रवाय च नमः आशिषेनाय च श्रद्धाय च नमः शूराय च बभिन्दते च नमो वर्मिने च वरोधिने च नमो बिल्बिने च कवचिने च नमः